ओम श्री गुरुभ्यो नमः। शन्न इंद्राग्नि शांति। हरि ओम। शन्न इंद्राग्नि भवतामवो भिषन्न इंद्रावरुण रातहव्या। शमिंद्रा सोमा सुविदाय संयोशन्न इंद्रा पूषणा वाजसातौ। शन्नो भगश्यमो न शंसो अस्तु शन्नः पुरं धिष्यमो सन्तु रायाः। शन्नः सत्यस्य सुयमस्य शंसः शन्नो अर्यमा पूरुजातो अस्तु। शन्नो धाता शमो धर्तानो अस्तु शन्न उरुचि भवत स्वदाभिः। शम्रोदसी बृहती शन्नो अदृशन्नो देवानां सुहवानि सन्तु। शन्नो अग्निर्ज्योतिरनीगो अस्तु शन्नो मित्रावरुणावश्विनाशम्। शन्न सुकृतां सुकृतानि सन्तु शन्न इशिरो अभिवातु वाताः। शन्नो द्यावा पृथिवी पूर्वहूतौ शमन्तरिक्षं दृशयेनो अस्तु। शन्न ओषधीर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु जिष्णुः। शन्न इन्द्रो वसुभिर्देवो अस्तु शमादित्येभिर्वरुणः सुशंसाः। शन्नो रुद्रो रुद्रेभिर्जलाशः शन्नस्त्वग्नाभिरिह शृणोतु। शन्नः सोमो भवतु ब्रह्म शन्नः शन्नो ग्रावाणः शमो सन्तु यज्ञाः। शन्नः स्वरूणां मितयो भवन्तु शन्नः प्रस्वा आशं वस्तु वेदैः। शन्नः सूर्य उरुचक्षा उदेतु शन्नः चतस्र प्रदिशो भवन्तु। शन्नः पर्वता ध्रुवयो भवन्तु शन्नः सिन्धवः शमो सन्त्वापाः। शन्नो अदितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुतस्वर्गाः। शन्नो विष्णुः शमो पूषानो अस्तु शन्नो भवित्रं शं वस्तु वायुः। शन्नो देवः सवितात्रायमाणः शन्नो भवन्तूषसो विभाति। शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्नः क्षेत्रस्य पतिरस्तु शम्भुः। शन्नो देवा विश्वदेवा भवन्तु शं सरस्वती सहदीभिरस्तु। शमाभिषाजः शमो रातिषाजः शन्नो दिव्याः पार्थिवा शन्नो अभ्याः। शन्नः सत्यस्य पदयो भवन्तु शन्नो अर्वन्तः शमो सन्तु गावाः। शन्नर्भवः सुकृतः सुहस्ताः शन्नो भवन्तु पितरो हवेषु। शन्नो अज एकपाद्देवो अस्तु शन्नो हिर्बुध्न्या आशंसमुद्रः। शन्नो अपाम्नपास्तु शन्नः प्रश्निर्भवतु देवगोपा। आदित्या रुद्रवसवो जुषन्तेदं ब्रह्म क्रियमाणन्वीयः। शृण्वन्तु नो दिव्याः पार्थिवासो गोजाता उदये यज्ञिया सह। ये देवानां
यज्ञिया यज्ञियानां मनोर्यजत्र अमृतार्धज्ञाः तेनो रासन्तामुरुगायमद्य यूयं पादस्वस्तिभिः सदा नः शंवतीः पारयन्त्येते तं पृच्छन्ति अभ्यान्तं यमाकेतुं य एवेदमिति ब्रवन् भासाकेतुं परिश्रुतं भारतीर्ब्रह्मवर्धनी संजानाना महिमादाय एवेदमिति ब्रवत् इन्द्रस्तं किं विभुं प्रभुं भानुनेयं सरस्वती येन सूर्यमरोजयद्येने मे रोदसी उभे जुषस्वाग्नि अंगिरः काण्वं मेध्यातिथिम् मा त्वा सोमस्य बर्बृहत् सुदस्य मधुमत्तमः त्वमग्ने अंगिरशोजस्वदेव वीतमः आशन्तमशन्तमाभिरभिष्टिभिः शान्ति स्वस्तिमा कुर्वता शन्नः कनीकृतद्देवः पर्जन्यो अभिवर्षतु शन्नो द्यावा पृथिवी शं प्रजाभ्यः शन्न एधि द्विपदे शं चतुष्पदे। ॐ